मामी एतस्मिन् चलचित्रे छात्रा शिक्षकयो मध्ये संलाप अस्ति। नमामि महोदये। नमामि कथमस्ति? सम्यक्। शोभनम्। वयम् एक निमेष कृते ध्यानं कुर्मः। अस्तु। हस्तौ घर्षित्वा नेत्रे परिस्थापयत, शनि शनि नेत्रे उन्मीलयत। शोभनम्। धन्यवाद। वयं किं करिष्यामः? खेलिष्यामः। ना, वयं पठिष्यामः। अस्तु। वयं क्रियापदानि पठिष्यामः। पठति, पठति। लिखति, लिखति। खादति, खादति। शीघ्रं शीघ्रं खादति, शीघ्रं शीघ्रं खादति। मंदं मंदं खादति, मंदं मंदं खादति। पिबति, पिबति। हसति, हा हा हा, हसति, हा हा हा। रोदिति, उआ उआ। रोदिति। करतालं कुरु, करतालं कुरु। इदानीं पंच फलनामानि वद। फलनामानि स्मरणम् अस्ति। आम्रम्, सेवम्, कदलीफलम्, दाडिमम्, कारवेल्लम्। ना, तिष्ठ तिष्ठ, कारवेल्लम् फलम् ना अस्ति। किम् अस्ति? शाकम् अस्ति, शाकम् अस्ति। क्षम्यताम्। चिंता मास्तु, तुभ्यं कारवेल्लम् रोचते। ना, बहु तिक्तं भवति, मह्यं न रोचते। इदानीं समय अभवत्, मया गन्तव्यम्। अस्तु। पुनर्दर्शनाय।